ओम नमो भगवते वासुदेवाय सान्द्रानन्दावबोधात्मकम् अनुपमिदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाता भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानां नम्राणां सन्निधत्ते सततमपि पुरैसैरनभ्यर्थितानभिः अर्थान् कामानजस्रं विदरसि परमानन्द सान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाडी द्रुममभिलषति व्यर्थम् अर्तिव्रजोऽयम् सूर्यस्पर्धि किरीटमूर्ध्वतिलगत् प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमात्रहसिदोलासं सुनासापुडं गण्ड्योदन्मकरापकुण्डलयुगं कण्डोज्वलत्कौस्तुभं त्वद्रुवं वनमाल्यकारपडल श्रीवत्सदीप्रं भजे केयूराङ्गद कङ्गणोत्तममहारत्नाङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गदगदा शङ्गारि पङ्गेरुकाम् काञ्चित् काञ्चन काञ्चिलाञ्चिदलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् पठन्तो नामानि प्रमदपरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकदाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमभिजते पूजनविधौ भवन्मूर्त्यालोके नयनमदते पादतुलसी परिक्राणे क्राणं श्रवणमपि ते चारुचरिते श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द दशकं 61 विप्रपत्न्यनुग्रहम् ततश्च वृन्दावनतोऽधिदूरतो वनं गतस्त्वं खलु गोपगोकुलैः हृदन्तरे भक्ततरद्विजङ्गना कदम्बकानुग्रहणाग्रहं वहन् ततो निरीक्ष्य शरणे वनान्तरे किशोरलोकं क्षुदिदं त्रिशाकुलम् अदूरदो यज्ञपरान् द्विजान् पर्प्रति व्यसर्जयोदि दिवया दिवियाचनायतान् गदेष्वदो तेष्वभिधाय तेभिधां कुमारकेशोदनयाजिषुप्रभो श्रुतिस्थिरा अप्यभिनिर्युक् न किञ्चिदूजुश्च महिसुरोतमाः अनादरात् खिन्नधियो हि बालकाः समाययुर्युक्तम् इदं हि जज्वसु चिरादभक्ता खलु ते महीसुराः कथं हि भक्तं त्वयि तैः समर्प्यते निवेदयध्वं गृहिणी जनाय मां दियेषुरन्यं करुणाकुला इमाः इति स्मितार्द्रं भवतेरितागताः ते दारकादारजनं ययाचिरे गृहीतनाम्नि त्वयि सम्भ्रमाकुलाः चतुर्विधं भोज्यरसं प्रगृह्यताः चिरं धृतत्वत्प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तूर्णमाययुः विलोलपिञ्जं चिकुरे कपोलयोः समुल्लसत्कुण्डलमाद्रमीक्षिते निधाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं समलोकयन्ददाः तदा जकाजित्वदुपागमोद्यतां गृहीतहस्तादयितेन यज्वना तदैव सञ्चिन्त्य भवन्तमञ्जसां विवेश कैवल्यमहोकृतिन्यसौ आदाय भोज्यान्यनुगृह्यता पुनः त्वदङ्गसङ्गस्पृहयोच्छ दीर्घं विलोक्य यज्ञाय विसर्जयन्निमाः चगर्तभर्तृन्नपि ता स्वगर्हणान् निरूप्य दोषं निजमङ्गना जने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुधतत्त्वैत्वम् अभिष्टदो द्विजैः मरुत्पुराधीश निरुन्धि मेघदान् श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते। थैंक यू।